नमः सोमाय सोमाय नमो नमः सोमाय च सोमाय नमो नमः सोमाय च सोमाय सोमाय च रुद्राय रुद्राय च सोमाय सोमाय च रुद्राय रुद्राय च रुद्राय च रुद्राय च रुद्राय च रुद्राय च नमो नमः रुद्राय रुद्राय च नमः नमस्ते नमस्ताम्राय ताम्राय नमस्ते नमस्ताम्राय ताम्राय ताम्राय नमो नमः ताम्राय च ताम्राय नमो नमः ताम्राय च ताम्राय च ताम्राय ताम्राय च अरुणाय अरुणाय च ताम्राय ताम्राय च अरुणाय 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 च अरुणाय च अरुणाय च अरुणाय च अरुणाय च अरुणाय अरुणाय च नमो नमः अरुणाय अरुणाय च नमः नमो नमः नमः शंगाय शंगाय नमः नमः शंगाय नमः शंगाय शंगाय नमो नमः शंगाय जल शंगाय नमो नमः शंगाय च शंगाय शंगाय च पशुपतये पशुपतये च शंगाय शंगाय च पशुपतये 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 च पशुपतये च पशुपतये च पशुपतये च पशुपतये पशुपतये च नमो नमः पशुपतये पशुपतये च नमः पशुपतये नमो नमः नमः उग्राय उग्राय नमः नमः उग्राय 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 नमो नमः उग्राय च उग्राय नमो नमः उग्राय च उग्राय च उग्राय उग्राय च भीमाय भीमाय च उग्राय उग्राय च भीमाय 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 च भीमाय च भीमाय च भीमाय च भीमाय च भीमाय भीमाय च नमो नमः भीमाय भीमाय च नमः नमस्ते नमः अग्रे वधाय नमस्ते नमः अग्रे वधाय नमो नमः अग्रे वधाय च चाग्रे वधाय नमो नमः अग्रे वधाय च अग्रे वधाय च दूरे वधाय दूरे वधाय चाग्रे वधाय अग्रे वधाय च दूरे वधाय अग्रे वधायेत्यग्रे वधाय वधाय दूरे वधाय च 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 दूरे वधाय दूरे वधाय च नमो नमः दूरे वधाय च नमः वधाय दूरे वधाय नमो नमः नमो हन्त्रे हन्त्रे नमः नमो हन्त्रे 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 नमो नमः हन्त्रे च हन्त्रे नमो नमः हन्त्रे च हन्त्रे च हन्त्रे हन्त्रे च हनीय च हन्त्रे हन्त्रे च हनीय च हनीय च नमो नमः हनीय च नमः नमः वृक्षेभ्यो वृक्षेभ्यो नमस्ते नमः वृक्षेभ्यः वृक्षेभ्यो नमो नमः वृक्षेभ्यो हरिकेशेभ्यो हरिकेशेभ्यो वृक्षेभ्यो नमो नमः वृक्षेभ्यो हरिकेशेभ्यो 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 वृक्षेभ्यो वृक्षेभ्यो हरिकेशेभ्यो नमो नमः हरिकेशेभ्यो वृक्षेभ्यो वृक्षेभ्यो हरिकेशेभ्यो नमः हरिकेशेभ्यो नमो नमः हरिकेशेभ्यो हरिकेशेभ्यो नमस्काराय नमो हरिकेशेभ्यो हरिकेशेभ्यो नमस्काराय हरिकेशेभ्यः नमस्काराय दाराय नमो नमस्काराय नमो नमस्काराय नमो नमस्काराय नमः ताराय नमो नमस्ताराय ताराय नमः शंभवे शंभवे नमस्ताराय ताराय नमः शंभवे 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 नमो नमः शंभवे च शंभवे नमो नमः शंभवे च शंभवे शंभवे च मयो भवे शंभवे शंभवे च मयो भवे शंभव इति शंभवे भवे मयो भवे च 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 नमो नमः मयो भवे च नमः नमो नमस्ते नमः शंकराय शंकराय नमस्ते नमः शंकराय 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 नमो नमः शंकराय शंकराय नमो नमः शंकराय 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 च मयस्कराय मयस्कराय च शंकराय शंकराय च मयस्कराय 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 च मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय मयस्कराय च नमो नमः मयस्कराय मयस्कराय च नमः मयस्करायेति मयः कराय नमो नमः शिवाय शिवाय नमस्ते नमः शिवाय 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 नमो नमः शिवाय च शिवाय नमो नमः शिवाय च शिवाय शिवाय च शिवतराय शिवतराय च शिवाय शिवाय च शिवतराय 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 च शिवतराय च शिवतराय च शिवतराय च शिवतराय शिवतराय च नमो नमस्ते शिवतराय शिवतराय च नमः शिवतरायेति शिवतराय नमस्ते नमस्ते तीर्थ्याय नमस्ते नमस्ते तीर्थ्याय
तीर्थाय तीर्थाय नमो नमस्तीर्थाय च तीर्थाय नमो नमस्तीर्थाय तीर्थ्याय च तीर्थ्याय तीर्थ्याय च कुल्याय कुल्याय च तीर्थ्याय तीर्थ्याय च कुल्याय कुल्याय च कुल्याय च कुल्याय च कुल्याय च कुल्याय च कुल्याय कुल्याय च नमो नमः कुल्याय कुल्याय च नमः नमस्ते नमः भार्याय भार्याय नमस्ते नमः भार्याय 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 नमो नमः भार्याय च भार्याय नमो नमः भार्याय च भार्याय च भार्याय भार्याय च भार्याय भार्याय च भार्याय भार्याय च भार्याय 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 च भार्याय च भार्याय च भार्याय च भार्याय च भार्याय भार्याय च नमो नमः भार्याय भार्याय च नमः नमो नमश्च नमः प्रतरणाय प्रतरणाय नमश्च नमः प्रतरणाय प्रतरणाय नमो नमः प्रतरणाय च प्रतरणाय नमो नमः प्रतरणाय च प्रतरणाय प्रतरणाय चोत्तरणायोत्तरणाय च प्रतरणाय प्रतरणाय चोत्तरणाय प्रतरणायेति प्रतरणाय चोत्तरणायोत्तरणाय च चोत्तरणाय च चोत्तरणाय च चोत्तरणाय च उत्तरणाय च नमो नमः उत्तरणाय च नमः उत्तरणाय तरणाय नमस्ते नमः आधार्याय आधार्याय नमस्ते नमः आधार्याय नमः आधार्याय आधार्याय नमो नमः आधार्याय च आधार्याय नमो नमः आधार्याय च आधार्याय च आधार्याय आधार्याय च लात्याय लात्याय च आधार्याय आधार्याय च लात्याय आधार्याय च आधार्याय लात्याय लात्याय च लात्याय च लात्याय च लात्याय च आलाद्याय च लाद्याय लाद्याय च नमो नमः लाद्याय लाद्याय च नमः लात्याय च लात्याय नमो नमः नमः शस्याय शस्याय नमः नमः शस्याय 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 नमो नमः शस्याय च शस्याय नमो नमः शस्याय च शस्याय शस्याय च भेण्याय भेण्याय च शस्याय शस्याय च भेण्याय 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 च भेण्याय च भेण्याय च भेण्याय च भेण्याय भेण्याय च नमो नमः भेण्याय भेण्याय च नमो नमस्ते नमस्ते गत्याय च गत्याय नमस्ते नमस्ते गत्याय गत्याय च गत्याय नमो नमः गत्याय च गत्याय नमो नमः गत्याय च गत्याय च गत्याय च गत्याय च प्रवाह्याय प्रवाह्याय च गत्याय च प्रवाह्याय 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 च प्रवाह्याय च प्रवाह्याय च प्रवाह्याय च प्रवाह्याय च प्रवाह्याय प्रवाह्याय च प्रवाह्याय च हिरण्याय नमो नमः हिरण्याय च हिरण्याय नमो नमः हिरण्याय च